द्रव्याणि यज्ञस्य काम्यः प्रियः रामीत्यग्निर्वदति तथेति वायुराहदत् अन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन् विशो यज्ञस्य दक्षिणाम् ओमेकामः समृद्ध्यताम् ॐ प्रजापतिस्त्रियाञ्जसः पुष्पयो दधात्तपम् कामस्य तृप्तिमानन्दम् तस्यादेवादयेहमा मोदः प्रमोद आनन्दः पुष्पयोर्निहितः स्वरः तृप्तेव कामस्य तृप्याणि दक्षिणानां प्रतिग्रहे मनसश्चित्तमागोजम् पादः सत्यमधीमहि सौनां रूपमन्नस्य यशस्वीश्रयतां मयि यथाहमस्याप्रभक्तस्त्रिये पुमान यथा स्त्री द्रुप्यते पुंसि प्रिये प्रिया एवं भगस्य द्रुप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदति तथेति वायुराहदत् अन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन् यशो यज्ञस्य दक्षिणाम् यज्ञो मे कामः समृद्ध्यताम् श्रियो मे कामः समृद्ध्यताम् ततो ब्रह्मग्रन्थिं कुर्यात् यो रक्षेलस्य लोके यत्तङ्क्रियादासे कामे यज्ञाता इति आशिषः समृद्ध्यै ग्रन्थिं गृह्णाति आशिष एवास्यामरिगृह्णाति पुमान्वयि ग्रन्थिः श्रीपत्नी तन्विधुनं धनमेवास्य यज्ञे करोति प्रजननाय प्रजायते प्रजया पशुभिर्यजमानः अग्ने विश्वेभिस्वनीकदेवेरोर्नामन्तं प्रथमश्रीदयोनिम् कुलायिनं घृतवन्तकं सवित्रे यज्ञं यजमानाय साधुः अर्थो वा एष आत्मनः यत्पत्नी यज्ञस्य धृत्या अशिथिलं भावाय सुप्रजस्वावयगुं सुपत्नीरुपसेति मेत्याह यज्ञमेव तन्मिथुनीकरोति ऊनेतिरिक्तं धीयाता इति प्रजाते महीनां वयोस्योषधीनागुं रस इत्याह रूपमेवास्यैतन्महिमानं व्यादष्टे तस्य ते क्षीयमानस्य निर्ववामि देवयज्ञाय इत्याह आशिषमेवैतामाशास्ते ब्रह्मणो वेद अमृतेनावृताम्बुरीं तस्मै ब्रह्मद ब्रह्माचा आयुकीर्तिं प्रदान् ददुः ब्रह्मग्रन्थे मुहूर्तः सममुहूर्तोऽस्तु ॐ सम्राजं च विराजञ्जाभिश्चेर्यासनागृहे लक्ष्मीराष्ट्रस्य मुखे प्रजामासकुं दुर्गामसे मानो हिंसे चादवे लोकामस्सम्बरसञ्जगत अभिप्रदग्ना श्रिया मा परिपादया जय भद्रेश्वर भगवान की भद्रकाली माता की जय भद्रकाली शरणं मम भद्रकाली शरणं मम भद्रकाली शरणं मम यो वैतां ब्रह्मणो वेद अमृतेनावृताम्बुरीं तस्मै ब्रह्मद ब्रह्मादा आयुकीर्तिं प्रदान् ददुः भागधेयेनैवैनं प्रणयते ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरते यावतीर्वै